ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। ॐ नमो भगवते वासुदेवाय। अथ एकविंशोऽध्यायः। विदुर उवाच स्वायम्भुवस्य च मनुर्वंशः परमसम्मतः कथ्यतां भगवन् यत्र मैथुनेनैधिरे प्रजाः। प्रियव्रतोत्तानपादौ सुतौ स्वायम्भुवस्य वै यथा धर्मं जुगुपतौ सप्तदीपवतीं महीं। तस्य वै दुहिता ब्रह्मन् देवहूतीति विश्रुता पत्नी प्रजापतेरुक्ता कर्दमस्य त्वया नघ। तस्यां स वै महायोगी युक्तायां योगलक्षणैः ससर्ज कतिधा वीर्यं तन्मे शुश्रूषवे वद। रुचिर्यो भगवान् ब्रह्मन् दक्षो वा ब्रह्मणः सुतः यथा ससर्ज भूतानि लब्ध्वा भार्यां च मानवीम्। मैत्रेय उवाच प्रजाः सृजेति भगवान् कर्दमो ब्रह्मणोदितः सरस्वत्यां तपस्तेऽपि सहस्राणां समादश। ततः समाधियुक्तेन क्रियायोगेन कर्दमः सम्प्रपेदे हरिं भक्त्या प्रपन्ना वरदाशुषं। तावत् प्रसन्नो भगवान् पुष्कराक्षः कृते युगे दर्शयामास तं क्षत्रः शाब्दं ब्रह्मा ददद बभो। शतं विराजमर्कावं सितपद्मोत्पलस्रजं स्निग्धनीलालकभ्रातं वक्त्राब्जं विरजम्बरं किरीटिनं कुण्डलिनं शङ्खचक्रगदाधरं श्वेतोत्पलक्रीडनकं मनस्पर्शस्मितेक्षणं विन्यस्तचरणाम्भोजं मंसदेशे गरुत्मतः दृष्ट्वा केवस्थितं वक्षः श्रियं कौस्तुभकन्दरं जातहर्षोपतन्मूर्धना क्षितौ लब्धमनोरथः गिरिभिस्त्वभ्यगृह्णात् प्रीति स्वभावात्मा कृताञ्जलिः। ऋषिरुवाच जुष्टं बताद्याखिलसत्त्वराशेः सांसिध्यमक्षणोस्तव दर्शनान्। यद्दर्शनं जन्मभिरीड्यसदरि राशासते योगिनो रूढयोगाः। ये मायया ते हतमेधसस्त्वदे पादारविन्दं भवसिन्धुपोतम्। उपासते कामलवायतेषां राशिसकामान् निरयेऽपि ये स्युः। तथा स चाहं परिभोडुकामः समानशीलां मे दधेनु। उपेयवान्मूलमशेषमूलं दुराशय कामदुघाङ्घ्रिपश्य। प्रजापतेस्ते वचसाधीशतन्त्या लोकः किलायं कामहतोऽनुबद्धः। अहं च लोकानुगतो वहामि बलिं च शुक्लानिमिषाय तुभ्यम्। लोकांश्च लोकानुगतान् पशूंश्च हित्वा श्रितास्ते चरणातपत्रम्। परस्परं त्वद्गुणवादसीधु पीयूषनिर्यापितधेयधर्माः। न ते जराक्ष्य प्रमिरायुरेषां
त्रयोदशारं त्रिशतं षष्टिपर्व षण्णेम्यनन्तच्छदियतृणाभि करालस्रोतो जगदाच्छिद्यधावत् एकस्वयं सञ्जगता शिश्रिक्षया द्वितीययात्मन्नदियोगमायया सृजस्य दः पासि पुनरग्रसिष्यसि यथुर्णनाभिर्भगवन् स्वशक्तिभिः नैतद्पदाधीशपदं तवेप्सितं यन्मायया न स तनुषे भूतसूक्ष्मम् अनुग्रायास्त्वपि यर्हि मायया लसत्तुलस्या तनुवा विलक्षितः तं त्वानुभूत्योपरतः क्रियार्थं स्वमायया वर्तितलोकतन्त्रं न मास्य वीक्षणं न मनीयपादै सरोजमल्पीयसि कामवर्षं ऋषिरुवाच इत्यप्यलीकं प्रणतोऽभ्यनाभस्तमा बभासे वचसामृतेन सुपर्णपक्षो परिरुचमानः प्रेमसमितोद्वीक्षणपरिभ्रमदभ्रो श्रीभगवानुवाच विदित्वा तव चैत्यं मे पुरैव समयोजितः यदर्थमात्मन्यमस्त्वयैवाहं समर्चितः न वै जातो मृषैव स्यात् प्रजाध्यक्षमदर्हणं भवद्भिदेष्वतितरां मयि संगृहीतात्मनां प्रजापतिसुतसम्भ्राट् मनुर्विख्यातमङ्गलः ब्रह्मावर्तं यो दिवसन् शास्ति सप्तार्णवामयम् स चेह विप्रराजर्षिर्महिष्या शतरूपया आयास्यति दिदृक्षुस्त्वां परशो धर्मकोविदः आत्मजामसितापाङ्गीं वयःशीलगुणान्वितां मृगयन्तीं पतिं दास्यत्यनुरूपायते प्रभु समाहितं ते हृदयं यत्रेमान् परिवत्सरान् सा त्वं ब्रह्मन्नृपवधूः काममाशो वदिष्यति यात आत्मभृतं वीर्यं नवधा प्रसविष्यति वीर्ये त्वदीये ऋषयः आदास्यन्त्यञ्जसा तं मनः त्वं च सम्यगनुष्ठाय निदेशं माहुषत्तमः मयेति अर्थे कृताशेष क्रियार्थो मां प्रपतस्यसि कृत्वा दयां च जीवेषु दत्त्वा चाभयमात्मवान् मय्यात्मानं स जगन् द्रक्ष्यस्यात्मनि चापि मां सहाहं स्वं सकलया त्वद्वीर्येण महामुने तव क्षेत्रे देवहूत्यां प्रणेष्ये तत्त्वसंहितां मैत्रेय उवाच एवं तमनुवास्याथ भगवान् प्रत्यगक्षजः जगाम बिन्दुसरसा सरस्वत्या परे श्रितान् निरीक्षतस्तस्य ययावशेषः सिद्धेश्वराभीष्टुतसिद्धमार्गः आकर्णयन् पत्ररथेन्द्रपक्षै रुच्चारितमस्तोममुदीर्णसाम अथ सम्प्रस्थिते शुक्ले कर्दमो भगवान् ऋषे आस्ते स्म बिन्दुसरसि तं कालं प्रतिपालयन् मनोस्यन्दनमास्थाय शातकौम्भपरिच्छदम् आरोप्य स्वां दुहितरं सवार्यः पर्यटन्महे तस्मिन् सुधन्वानानि भगवान् यत समादिशति उपायादाश्रमपदं मुनेः शान्ताव्रतस्य तद् यस्मिन् भगवतो नेत्रान् न्यपतन्नश्रुबिन्दवः कृपया सम्परीतस्य प्रपन्नेऽर्पितया वृषम्
तद्वै बिन्दुसरो नाम सरस्वत्या परिप्लुतं पुण्यं शिवामृतजलं महर्षि गणसेवितं पुण्याद्रोमलताजालये कूजत पुण्यमृगद्विजये सर्वर्तुफलपुष्पाढ्यं वनराजी श्रियान्वितं मत्तद्विजा गणैर्जुष्टं मत्ता भ्रमरविभ्रमं मत्ता बर्हिनटाटूप माह्वयन् मत्तकोकिलं कदम्ब चम्पकाशोक करञ्जा बकुलाशनैः कुन्दा मदा मन्दार कुटजैश्च्युतपोतैरलङ्कृतं कारण्डवे प्लवैर्हंसैः कुररैर्जलकुक्कुटैः सारसैः चक्रवाकैश्च चकोरैर्बल्गपूजितं तथैव हरिणैः क्रोडैः स्वाभिदे गवयकुञ्जरैः गोपुच्छैर्हरिभिर्मर्गैर्नकुलैर्नाभिभिर्वृतं प्रविश्य तत्तीर्थवरमादिराजः सात्मजः ददर्श मुनिमासीनं तस्मिन्नूतहुताशनं विद्योतमानं वपुषा तपस्युग्रयुजाचिरं नातिक्षामं भगवतः स्निग्धापाङ्गावलोकनान् तद्व्याहृतामृतकलाय पीयूषश्रवणेन च प्रांशुं पद्मपलासाक्ष्यं जटिलं चीरवाससम् उपसंसृत्य मलिनं यथार्हाणं संस्कृतम् अथोटजमुपायातं नृदेवं प्रणतं पुरः सपर्यया पर्यगृह्णात् प्रतिनन्द्यानुरूपय गृहीतार्हणमासीनं संयतं प्रीणयन् मुनिः स्मरन् भगवदादेशं मिथ्याश्लक्षणया गिराय नूनं संक्रमणं देवाय सतां संरक्षणायते पदाय च सतां यस्त्वं हरे शक्तिर्हि पालिनी युर्केन्द्वग्निन्द्रवायूनां यमधर्मा प्रचेतसां रूपाणि स्थानादत्से तस्मै शुक्लायते नमः न यथा रथमस्थाय जैत्रं मणिगणार्पितं विस्फुरजच्चण्डको दण्डो रथेन त्रासयन्नगान् स्वसैन्यचरणाक्षुण्णं वेपयन्मण्डलं भुवः विकर्षन् प्रियतिं सेनां पर्यटास्यं सुमानिव तदैव सेतवः सर्वे वर्णाश्रमनिबन्धनाः भगवद्रचिता राजन् विद्येरन्वत दस्युवे अधर्मश्च समेदेत लोलुपर्व्यङ्कुशर्नृवे शयाने त्वयि लोकोऽयं दस्युग्रस्तो विनङ्क्ष्यति अथापि पृच्छे त्वां वीर यदर्थं त्वमियागतः तद्वयं निर्व्यलीकेन प्रतिपद्यामहे हृदा। ओम जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे एकविंशोऽध्यायः।